निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत् निर्माणमोहाः ஜித்தோஷா அதாத்மத்தை விமுக்து அமூா பதம் அவங்க निर्मानमोहाजितसङ्गदोषा निर्मानमोहाजित सङ्गदोषा अध्यात्मनित्या विनिवृत्त कामाः अध्यात्मनित्या विनिवृत्त कामाः द्वन्द्वैर्विमुक्ताः सुख दुःखसञ्ज्ञैः द्वन्द्वैर्विमुक्ताः पद गच्छन्त्यमूढा पदमव्ययन्तत् निर्मानमोहाजितसङ्गदोषा अध्यात्मनिद्या विनिवृत्तकामाः निर्मानमोहाजितसङ्गदोषा अध्यात्मनिद्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसञ्ज्ञैर्गच्छन्त्य मूढाः पदमव्ययन्तत् द्वन्द्वैर्विमुक्ता सुखदुःखसञ्ज्ञैर्गच्छन्त्य मूढा पदमव्ययन्तत् निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैर्गच्छन्त्यमूढाः पदमव्ययन्तत निर्माणमोहाजिरसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसं नैर्गच्छन्त्य